देवस्य त्वा सवितुः प्रथमे अश्विनोर्बाहुभ्याम् पोष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियंसते बलायाभिषिञ्चामि अर्यमणम् बृहस्पतिमिन्द्रम् दानाय चोदय वाचं विष्णुगुं सरस्वतीगुं सवितारम् च वाजिनम् सोमगुं राजानम् वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगुं सौर्यम् ब्रह्माणम् च बृहस्पतिम् देवस्य वैश्वदेवो वा अश्वः नानादेवत्याः पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मात् नानारूपाः पशवः बहुरूपा भवन्ति तस्मात् रचना भवति द्वादश मासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जे भवति ऊर्ग्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यै सोमो वा एतस्य राज्यमादत्